सख्यापः कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् गोष्पदीकृतवाराशिं नशकीकृतराक्षसं रामायणमहामालारत्नं वन्दे निरात्मजम् अंजनानन्दनं वीरं जानकी शोकनाशनं कपीसमक्षहन्तारं वन्दे लङ्काभयङ्करम् उल्लङ्घ्य सिन्धोः सलिलं सलीलं यशोकवह्निं जनकात्मजायाः आदाय तेनैव ददाह लङ्कां नमामि तं प्राञ्जलिराञ्जनेयम् आञ्जनेयमतिपाटलाननं काञ्चनाद्रिकमनीयविग्रहं पारिजाततरुमूलवासिनं भावयामि पवमाननन्दनं यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। वेदवेद्ये परे पुंसि जाते दशरथात्मजे वेदप्राचेतसा दासेत् साक्षात् रामायणात्मनः माता रामो मत्पिता रामभद्रो भ्राता रामो मत्सखा राघवेशः सर्वस्वं मे रामचन्द्रो दयाळुः नान्यं दैवं नैव जाने न जाने नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। हरिः ओम्। ततो रावणनीतायाः सीतायाः शत्रुघर्षणः ये शपथमन्वेष्टुं चारणाचरिते पथि। ससागरं दानवपन्नगायुधं बलेन विक्रम्य महोर्विमालिनं निपत्य तीरे च महोरथेस्तदा ददर्श लङ्काम् अमरावतीमिव। ससागरमनादृश्यम् अतिक्रम्य महाबलः त्रिकूटशिखरे लङ्कां स्थितां स्वस्थो ददर्शः। ततः पादपमुक्तेन पुष्पवर्षेण वीर्यवान् अभिवृष्टः स्थितस्तत्र बभौ पुष्पमयो यथा योजनानां शतं श्रीमान् स्थित्वा अपि उत्तमविक्रमः अनिश्वसन् कपिस्तत्र नग्लानिमधिगच्छति शतान्यहं योजनानां क्रमेयं सुबहून्यपि किं पुनः सागरस्यान्तं संख्यातं शतयोजनम् स तु वीर्यवतां श्रेष्ठः प्लवतामपि चोत्तमः जगाम वेगवान् लङ्कां लङ्घयित्वा महोदधिम् शाद्वलानि च नीलानि गन्धवन्ति वनानि च गण्डवन्ति च मध्येन जगाम नगवन्ति च शैलांश्च सरसञ्छन्नान् वनराजीश्च पुष्पिताः अभिचक्राम तेजस्वी हनुमान् प्लवगर्षभः स तस्मिन् च अचले तिष्ठन् वनानि उपवनानि च स नगाग्रे च तां लङ्कां ददर्श पवनात्मजः सरलान् कर्णिकारांश्च खर्जूरांश्च सुपुष्पितान् प्रियाळान् मुचुलिन्दांश्च कुडजान् केतकानपि प्रियङ्गून् गन्धपूर्णांश्च नीपान् सप्तच्छदांस्तथा असनान् कोविदारांश्च करवीरांश्च पुष्पितान् पुष्पभारनिबद्धांश्च तथा मुकुलितानपि पादपान् विहगाकीर्णान् व्यापीः पद्मोत्स्मरायुताः आक्रीडान् विविधान् रम्यान् विविधांस्तु जलाशयान् सन्दतान् विविधैर्वृक्षैः सर्वत्र फलपुष्पितैः उद्यानानि च रम्याणि ददर्श कपिकुञ्जरः
समासाद्य च लक्ष्मीवान् लङ्कां रावणपालितां परिखाभिः सपद्माभिः त्वत्पदाभिरलङ्कृताम् सीतापहरणार्थेन रावणेन सुरक्षिताम् समन्ताद्विचरद्भिश्च राक्षसैरुग्रधन्विभिः काञ्चनेनावृतं रम्यां प्राकारेण महापुरीम् ग्रहैश्च ग्रहसङ्काशैः शारदां वरदैः पाण्डुराभिप्रतोडिभिः उज्जाभिः अभिसंवृताम् अट्टादशताकीर्णां पताकाध्वजमालिनीं स्तोरणैः काञ्चनैर्दिव्यैर्लतापङ्क्तिविचित्रितैः ददर्श हनुमान् लङ्कां दिवि देवपुरीमिव गिरिमूर्ध्नि स्थितां लङ्कां पाण्डुरैर्भवनैः शुभैः ददर्श स कपिः श्रेष्ठः पुरमाकाशगं यथा पालितां राक्षसेन्द्रेण निर्मितां विश्वकर्मणा प्लवमानमिवाकाशे ददर्श हनुमान् पुरीम् वप्रप्राकारजघानां विपुलां नवाम्बराम् शतघ्नीशूलकेशान्ताम् अट्टालकवतंसकाम् मनसेन कृतां लङ्कां निर्मितां विश्वकर्मणा द्वारमुत्तरमासाद्य चिन्तयामास वानरः कैलासशिखरप्रख्यालिखन्तीमिवाम्बरम् दीयमानामिवाकाशम् उच्छ्रितैः भवनोत्तमैः सम्पूर्णा राक्षसैर्घोरैर्नागैः भगवतीमिव अचिन्त्यां सुकृतां स्पष्टां कुबेराध्युषितां पुरा दंष्ट्रिभिर्बहुभिः शूरैः शूलपट्टिसपाणिभिः रक्षितां राक्षसैर्घोरैः गुहाम् आशीविषैरिव तस्याश्च महतीं गुप्तिं सागरं च निरीक्ष्य सः रावणं च रिपुं घोरं चिन्तयामास वानरः आगत्यापीह हर्यो भविष्यन्ति निरर्थकाः न हि युद्धेन वै लङ्का शक्या चेतुं सुरैरपि इमां च विषमां दुर्गां लङ्कां रावणपालिताम् प्राप्यापि स महाबाहुः किं करिष्यति राघवः अवकाशो न सान्तस्य राक्षसेष्यभिगम्यते न दानस्य न भेदस्य नैव युद्धस्य दृश्यते चतुर्णामेव हि वानराणां महात्मनां वालिपुत्रस्य दीनस्य मम राज्ञस्य धीमतः यावज्जानामि वैदेहीं यदि जीवति न वा न वा तत्रैव चिन्तयिष्यामि दृष्ट्वा तां जनकात्मजाम् ततः स चिन्तयामास मूर्तं कपिकुञ्जरः गिरिशृङ्गे स्थितस्तस्मिन् रामस्य अभ्युदये रतः अनेन रूपेण मया न शक्या रक्षसां पुरी प्रवेष्टुं राक्षसैर्गुप्ता क्रूरैर्बलसमन्वितैः उग्रोजसो महावीर्या बलवन्तश्च राक्षसाः वञ्चनीया मया सर्वे जानकीं परिमार्गता लक्ष्येण रूपेण रात्रौ लङ्कापुरी मया प्रवेष्टुं प्राप्तकालं मे कृत्यं साधयितुं महत् तां पुरीं तादृशीं दृष्ट्वा दुराधर्षां सुरासुरैः हनुमान् चिन्तयामास विनिश्चित्य मुहुर्मुहुः केनोपायेन पश्येयं मैथिलीं जनकात्मजाम् अदृष्टो राक्षसेन्द्रेण रावणेन दुरात्मना न विनश्येत् कथं कार्यं रामस्य विदितात्मनः एकामेकश्च पश्येयं रहिते जनकात्मजा भूताश्चार्था विवद्यन्ते देशकाल विरोधिता विक्लवं दूतमासाद्य तमः सूर्योदये यथा अर्थानर्थान्तरे बुद्धिर्निशितापि न शोभते घातयन्ति हि कार्याणि दूताः पण्डितवानिनः न विनश्येत् कथं कार्यं वैक्लव्यं न कथं भवेत् लङ्घनं च समुद्रस्य कथं नु न वृथा भवेत् मयि दृष्टे तु रक्षोभिः रामस्य विदितात्मनः भवेद् व्यर्थमिदं कार्यं रावणानर्थमिच्छतः न हि शक्यं क्वचित् स्थातुम् अविज्ञातेन राक्षसैः अपि राक्षसरूपेण किमुदान्येन केनचित् वायुरप्यत्र न ज्ञातश्च चरेदिति मतिर्मम
न ह्यस्य विद्धं किञ्चित् राक्षसानां बलीयसाम् इहाहं यदि तिष्ठामि स्वेन रूपेण संवृतः विनाशोपयास्यामि भर्तृर्धस्य हीयते ततहं स्वेन रूपेण रजन्यां ह्रस्वतां गतः लङ्कामभिपतिष्यामि राघवस्यार्थसिद्धये रावणस्य पुरीं रात्रौ प्रविश्य सुताम् विचिन्वन् भवनं सर्वं द्रक्ष्यामि जनकात्मजाम् इति संचिन्त्य हनुमान् सूर्यस्यास्तमयं कपिः आजगाङ्क्षे तदा वीरो वैदेह्या दर्शनोत्सुकः सूर्ये चास्तङ्गते रात्रौ देहं संक्षिप्य मारुतिः वृषदंशकमात्रः सन् बभूवाद्भुतदर्शनः प्रदोषकाले हनुमांस्तोर्णमुत्पत्य वीर्यवान् प्रविवेश पुरीं रम्यां सुविभक्तमहापथाम् प्रासादमालावृतां स्तम्भैः काञ्चनराजतैः शातकुम्भमयैर्जालैः गन्धर्वनगरोपमाम् सप्तभौमाष्टभौमश्च सददर्श महापुरीं तलैः स्फटिकसङ्कीर्णैः कार्तस्वरविभूषितैः वैडूर्यमणिचित्रैश्च मुक्ताजालविभूषितैः तलैः विशुभिरेतानि भवनान्यत्र रक्षसाम् काञ्चनानि विचित्राणि तोरणानि च रक्षसाम् लङ्कामुद्योतयामासुः सर्वतः समलङ्कृताम् अचिन्त्यामद्भुताकाराम् दृष्ट्वा लङ्काम् महाकपिः आसीद्विषण्णो हृष्टस्य वैदेह्या दर्शनोत्सुकः स पाण्डुरोद्विग्धविमानमालिनीम् महार्हजाम्बूनदजाततोरणाम् यवस्विनी रावणबाहुपालिताम् क्षपाचरैर्भीमबलैः समावृताम् चन्द्रोऽपि साचिव्यमिवास्य कुर्वन् तारागणैर्मध्ये गतो विराजन् ज्योत्स्नावितानेन वितत्य लोकम् उत्तिष्ठतेनैकसहस्ररश्मिः शङ्खप्रभम् क्षीरमृणालवर्णम् उद्गच्छमानम् व्यवभासमानम् ददर्श चन्द्रम् स हरिप्रवीरः पोप्लूयमानम् सरसीनहंसम् इति श्रीमद् वाल्मीकि रामायणे सुन्दरकाण्डे द्वितीयः सर्गः समाप्तः। अथ तृतीयः सर्गः। सलम्बशिखरे लम्बे लम्बतो यदसन्निभे सत्त्वमास्थाय मेधावी हनुमान् मारुतात्मजः निशिलङ्काम् महासत्त्वो विवेश कपिकुञ्जरः रम्यगान्नतोयाढ्याम् पुरीम् रावणपालिताम् शारदाम्बुधरप्रख्यैः भवनैः उपशोभिताम् सागरोपमनिर्घोषाम् सागरानिलसेविताम् सुपुष्टबलसंहृष्टाम् यथैव विटपावती चारुतोरणनिर्यूहाम् पाण्डुरद्वारतोरणाम् भजगाचिरिताम् गुप्ताम् शुभाम् भोगवतीमिव ताम् सविद्युद्घनाकीर्णाम् ज्योतिर्मार्गनिषेविताम् मन्दमारुतसञ्चाराम् यथेन्द्रस्यामरावतीम् शातकुम्भेन महता प्राकारेण अभिसंवृताम् किङ्किणीजालघोषाभिः पताकाभिरलङ्कृताम् आसाद्य सहसा हृष्टः प्राकारमभिपेदिवान् विस्मयाविष्टहृदयः पुरीमालोक्य सर्वतः जाम्बूनदमयैर्द्वारैर्वैडूर्य कृतवेदिकैः वज्रस्फटिकमुक्ताभिः मणिकुट्टिमभूषितैः तप्तहाटकनिर्यूहैः राजतामलपाण्डुरैः वैडूर्यकृतसोपानैः स्फटिकान्तरपांसुभिः चारुसंयवनोपेतैः खम्योत्पतितैः शुभैः क्रौञ्चवर्हिणसङ्घृष्टैः राजहंसनिषेवितैः
तूर्याभरणनिर्घोषैः सर्वदा प्रतिनादिताम् वसोकसारा प्रतिमां त्वां वीक्ष्य नगरीं ततः खमिव उत्पतितां लङ्कां जहर्ष हनुमान् कपिः तां समीक्ष्य पुरीं रम्यां राक्षसाधिपतेः शुभाम् अनुत्तमावृद्धिरितां चिन्तयामास वीर्यवान् नेयमन्येन नगरी शिक्या धर्षयितुं बलात् रक्षिता रावणबलैरुद्यतायुधधारिभिः कुमुदाङ्गदयोर्वापि सुषेणस्य महाकवेः प्रसिद्धेयं भवेद्भूमिः द्विविदयोरपि विवस्वतस्तनूजस्य हरेश्च कुशपर्वणः वृक्षस्य केतुमालस्य मम चैव गतिर्भवेत् समीक्ष्य तु महाबाहु राघवस्य महापराक्रमम् लक्ष्मणस्य च विक्रान्तमभवत् प्रीतिमान् कपिः तां रत्नवसनोपेतां कोष्ठागारावदंसकाम् यन्त्रागारास्तनीं वृद्धां प्रमदामिव भूषिताम् तां नष्टतिमिरां दीप्तैर्भास्वरैश्च महागृहैः नगरीं राक्षसेन्द्रस्य स तदर्श महाकविः अधसा हर्षाद्दूतम् प्रविशन्तं महाबलम् नगरी स्वेन रूपेण तदर्श पवनात्मजम् सा तं हरिवनं दृष्ट्वा लङ्का रावणपालिता स्वयमेवोत्थिता तत्र विकृताननदर्शना पुरस्तान् कविवर्यस्य वायुसूनोरतिष्ठत मुञ्चमाना महानादम् अब्रवीत् पवनात्मजम् कस्त्वम् केन च कार्येण ह्यः प्राप्तो वनालय कथयस्वेह यत्तत्त्वम् यावत् प्राणाधरन्ति ते न शक्यम् खल्वियम् लङ्का प्रवेष्टुम् वानरत्वया रक्षिता रावणबलैरभिगुप्ता समन्ततः अधतामब्रवीद्वीरो हनुमानग्रतस्थिताम् कथयिष्यामि ते तत्त्वम् यन्मां त्वम् परिपृच्छसि का त्वम् विरूपनयन पुरद्वारेव तिष्ठसि किमर्थं चापि मां वृद्ध्वा निर्भत्सयसि दारुणा हनुमद्वचनं श्रुत्वा लङ्का सा कामरूपिणी उवाच वचनं वृद्धा परुषं पवनात्मजम् अहं राक्षसराजस्य रावणस्य महात्मनः आज्ञा प्रतीक्षा दुर्धर्षा रक्षामि नगरीमिमाम् न शक्या मामवज्ञाय प्रवेष्टुं नगरी त्वया अद्य प्राणैः परित्यक्तः स्वप्स्यसे निहतो मया अहं हि नगरी लङ्का स्वयमेव प्लवङ्गम सर्वतः परिरक्षामि एतत्ते कथितं मया लङ्काया वचनं श्रुत्वा हनुमान् मारुतात्मजः यत्नवान् स हरिश्रेष्ठः स्थितस्तैल इवापरः सतां स्त्रीरूपविकृतां दृष्ट्वा वानरपुङ्गवः आवभाषेथ मेधावी सर्ववान् प्लवगर्षभः द्रक्ष्यामि नगरीं लङ्कां साष्टप्राकारतोरणाम् इत्यर्थमिह सम्प्राप्तः परं कौतूहलं हि मे वनान्युपवनानीह लङ्कायाः काननानि च सर्वतो गृहमुख्यानि द्रष्टुमागमनं हि मे तस्य तद्वचनं श्रुत्वा लङ्का सा कामरूपिणी भूय एव पुनर्वाक्यं बभाषे परुषाक्षरम् मामनिर्जित्य दुर्बुद्धे राक्षसेश्वरपालिताम् न शक्यमद्य ते द्रष्टुं पुरीयं वनराधमा ततः स कव्यार्दूलस्तामुवाच निशाचरीं दृष्ट्वा पुरीमिमां भद्रे पुनर्यास्ये यथा गतम् ततः कृत्वा महानादं सा वै लङ्का भयावहम् तलेन वानरश्रेष्ठं ताडयामास वेगिता ततः स कपिशार्दूलो लङ्कया ताडितो भृशम् ननादमः सुमहानादं वीर्यवान् पवनात्मजः ततः संवर्तयामास वामहस्तस्य सोऽङ्गुलीः मुष्टिना अभिजघानैनाम्
हनुमान् क्रोधमूर्च्छितः स्त्रीचेति मन्यमानेन नातिक्रोधः स्वयं कृतः साधु तेन प्रहारेण विह्वलाङ्गी निशाचरी पपात सहसा भूमौ विकृताननदर्शन ततस्तु हनुमान् राज्ञस्तां दृष्ट्वा विनिपातिताम् कृपां जगार तेजस्वी मन्यमान स्त्रियां दुतां ततो वै वृषसंविघ्ना लङ्का सा गद्गदाक्षारम् उवाचागर्वितं वाक्यं हनुमन्तं प्लवङ्गमम् प्रसीदस्व महाबाहो त्रायस्व हरिसत्तमा समये सौम्य तिष्ठन्ति सत्त्ववन्तो महाबलाः अहं तु नगरी लङ्का स्वयमेव प्लवङ्गमा निर्जिताहं त्वया वीर विक्रमेण महाबला इदं तु तथ्यं शृणु वै ब्रुवन्द्या मे हरीश्वर स्वयं भुवा पुरा दत्तं वरदानं यथा मम यदा त्वां वानरः कश्चित् विक्रमात् वशमानयेत् तदा त्वया हि विज्ञेयं रक्षसां भयामागतम् स हि मे समयः सौम्या प्राप्तोऽद्य तव दर्शनात् स्वयं भूविहितः सद्यो न तस्यास्ति व्यतिक्रमः सीतानिमित्तं राज्ञस्तु रावणस्य दुरात्मनः रक्षसां चैव सर्वेषां विनाशः समुपागतः तत्प्रविश्य हरिश्रेष्ठ पुरीं रावणपालितां विदत्सु सर्वकार्याणि यानि यानि वाञ्छसि प्रविश्य शापोपहतम् हरीश्वर शुभां पुरीं राक्षस राजपालितां यदृच्छया त्वं जनकात्मजां सतीं विमार्ग सर्वत्र गतो यथा सुखम् इति श्रीमद् वाल्मीकि रामायणे सुन्दरकाण्डे तृतीयः सर्गः समाप्तः। यदक्षरपदभ्रष्टं मात्राहीनं चेत् भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते। बुद्धिर्बलं यशोधैर्यं निर्भयत्वम् अरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात्